श्रीगुरुभ्यो नमः। ओं नमो भगवते वासुदेवाय। ओं श्रीकृष्णाय परब्रह्मणे नमः। अथ चतुश्चत्वारिंशत्तमं दशकं जातकर्मनामकरणवर्णनम्। गूढौ वसुदेवगिरा कर्तुं ते निष्क्रियस्य संस्कारान् हृद्गतहोरातत्वः गर्गमुनिस्त्वद्गृहं विभो गतवान्। नन्दोऽथ नन्दितात्मा वृन्दिष्टं मानयन्नमुय्यमिनां मन्दस्मितार्द्रमूचे त्वत्संस्कारान् विधातुमुत्सुकधीः। यदुवंशाचार्यत्वात् सुनिभृतमिदमार्यकार्यमिति कथयन् गर्गो निर्गतपुलकः चक्रे तव साग्र्यजस्य नामानि। कथमस्य नाम कुर्वे सहस्रनाम्नो यनन्तनाम्नो वा इति नूनं गर्गमुनिः चक्रे तव नाम रहसि विभो। कृषिधातुणकाराभ्यां सत्तानन्दात्मतां किलाभिलपते जगदघकषित्वं वा कथयदृशिः कृष्णनाम ते व्यतनोत्। अन्यांश्च नामभेदान् व्याकुर्वन्नग्रजे च रामादि अतिमानुषानुभावं न्यगदत्वामप्रकाशयन् पित्रे। स्निह्यति यस्तव पुत्रे मुह्यति स न मायिकैः पुनः शोकैः द्रुह्यति यः स तु नश्येर् इत्यवदत्ते महत्त्वं ऋषिवर्यः। जेष्यति बहुतरदैत्यान् नेष्यति निजबन्धुलोकममलपदं शोष्यसि सुविमलकीर्तिः अस्येति भवद्विभूतिमृषिरुचे। अमुनैव सर्वदुर्गं तरितास्थकृतास्थमत्र तिष्ठध्वं हरिरेवेत्यनभिलपन् इत्यादित्वां वर्णयत्स मुनिः। गर्गेऽथ निर्गतेऽस्मिन् नन्दितनन्दादिनन्द्यमानस्त्वं मद्गदमुद्गतकरुणः निर्गमय श्रीमरुत्पुराधीश। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो